भार्यामहल्यां ब्रह्मणस्तुताम् इत्युक्त्वा राघवं हस्ते गृहीत्वा मुनिपुङ्गवः दर्शयामास चाहल्यामुग्रेण तपसा स्थिताम् रामशिलां पदां सृष्ट्वा तां चापस्य तपोधनाम् न नाम राघवो हल्यां रामोऽहमिति चाब्रवीत् ततो दृष्ट्वा रघुश्रेष्ठं पीतकौसेयवाससम् चतुर्भुजं शङ्खचक्रगदा पङ्कजधारिणं धनुर्बाणधरं रामं लक्ष्मणेन समन्वितम् स्मितवक्त्रं पद्मनेत्रं श्रीवत्साङ्कितवक्षसं नीलमाणिक्यसङ्कासं द्योतयन्तं दिशोदश दृष्ट्वा रामं दमानाथं हर्षविस्वापितेक्षणा गौतमस्य वचः स्मृत्वा ज्ञात्वा नारायणं परम् सम्पूज्य विधिवद्राममर्यादिभिरनिन्दिता हर्षाश्रुज्वलनेत्रान्ता दण्डवत् प्रणिपद्य सा उत्थाय च पुनर्दृष्ट्वा रामं राजीवलोचनम् फलकाङ्कित सर्वाङ्गा गिरा गद्गदयै लता अहल्योवाच अहो कृतार्थास्मि जगन्निवासते पादाब्ज संलग्नरजकणानहम् स्पृशामि यत्पद्मज शङ्करादिभिर्विमुह्यते रन्ध्यतमानसै सदा अहो विचित्रम् तव रामश्रेष्ठितम् मनुष्यभावेन विमोहितम् जगत् चलस्य जस्रम् चरणाधिवर्जितः सम्पूर्णानन्दमयोतिमायिकः यत्पादपङ्कज परागपवित्रगात्रा भागीरथी भवविरिञ्चिमुखान् पुनाति साक्षात् स एव मम दृग्विषयो यदास्ते किं वर्जते मम पुरा कृतभागधेयम् मध्यावतारे मनुजाकृतिम् हरिम् रामाभिधेयम् रमणीयदेहिनम् धनुर्धरम् पद्मविशाललोचनम् भजामि नित्यम् न पराम् भजिष्ये यत्पादपङ्कजरजश्रुतिभिर्विमृग्यम् यन्नाभिपङ्कज भवकमलासनश्च यन्नाम सादरशिको भगवान् पुरारेस्तम् रामचन्द्रमनिशम् हृदि भावयामि यस्यावतारचरितानि विरिञ्चि लोके गायन्ति नारदमुखा भव पद्मजाद्याः आनन्दजाश्रुपरिषिक्तकुचाग्रसीमा वागीश्वरी च तमहम् शरणम् प्रपद्ये सोऽयम् परात्मा पुरुषपुराणा एकः स्वयम् ज्योतिरनन्त आद्यः मायादनम् लोकविमोहनीयाम् दत्ते परानुग्रहयेष रामः अयम् हि विश्वोद्भव संयमानामेकस्वमाया गुणबिम्बितो यः विरिञ्चि विष्णीश्वरनामभेदाम् दत्ते स्वतन्त्र परिपूर्ण आत्माम् नमोऽस्तु ते ताराम तवाङ्ग्रिपङ्कजम् श्रिया धृतम् वक्षशिलालितम् प्रियात् आक्रान्तमेकेन जगद्रयम् पुराध्येयम् मुनीन्द्रैरभिमानवर्जितैः जगदामाधिभूतस्त्वम् जगत्त्वम् जगदाश्रयः सर्वभूते स्वसंयुक्ता एको भाति भवान् परः ओङ्कारवाच स्वम् राम वाचाम विषयः पुमान् वाच्य वाचकभेदेन भवानेव जगन्मयः कार्याकारणकर्तृत्वा फलसाधनभेदतः एको विभासि राम त्वम् मायया बहुरूपया त्वन्मायामोहितदियस्त्वाम् न जानन्ति तत्त्वतः मानुषम् त्वाभिमन्यन्ते मायिनम् परमेश्वरम् आकाशपद्मम् सर्वत्र बहिरन्तर्गतोमलः असङ्को ह्यचलो नित्यः सिद्धो बुद्धः सदम् व्ययः येषि मूढाहमज्ञाते तद्मम् जाने कदम् विभो तस्मात् ते शतशो रामा नमस्कुर्यामनन्यदीः देवमे यत्र कुत्रापि स्थिताया अपि सर्वदा त्वत्पादकमले सक्ता भक्तिरेव सदास्तु मे नमस्ते पुरुषाध्यक्षा नमस्ते भक्तवत्सला नमस्ते सुहृषीकेशा नारायण नमोऽस्तु ते भव भयहरमेकम् भानुकोटिप्रकाशम् करधृतशरचापङ्कालमेघाववासम् कनकरुचिरवस्त्रम् रत्नवत्कुण्डलाद्यम् कमलविशदनेत्रम् सानुजम् राममीडे स्तुत्वैवम् पुरुषम् साक्षात्तु राघवम् पुरतस्य तम् परिक्रम्य प्रणम्यासु सानुज्ञाता ययोपतिम् अहल्यया कृतम् स्तोत्रम् यः पठेद्भक्ति संयुतः
समुच्यते किलैः पापैः परम् ब्रह्माधिगच्छति पुत्राध्यन्ते पतेद्भक्त्या रामम् हृदि निधाय च संवत्सरेण लभते वन्ध्या अपि सुपुत्रकम् सर्वान् कामान् अवाप्नोति रामचन्द्र प्रसादतः ब्रह्मज्ञो गुरुतल्पगोऽपि पुरुषः स्तेयी सुरापोऽपि वा मातृभातृभिहिम् स कोऽपि सततम् भोगैकबद्धातुरः नित्यम् स्तोत्रमिदम् जपन् रघुपतिम् भज्ञा हृदि स्तम् स्मरन् ध्यायन्मुक्तिमुपैति किम् पुनरसौ स्वाचारयुक्तो नरः।